दशमस्कन्धः अथैकत्रिंशोऽध्यायः 31st chapter गोपिका गीतम् गोप्य ऊचुः जयति ते अधिकम् जन्मना व्रजः जयत इन्दिरा शश्वदत्रहि दृश्यता उतावकाः त्वयिधृतासवः त्वां विचिन्वते वदुदाशये साधुजात सत्सरसिजोदर श्रीमुषादृशा रतनाथ ते अशुल्कदासिकाया वरद निघ्नतो नेह किं वदः विषजलाप्यया व्याळराक्षसा वर्षमारुता वैद्युतानला समयात्मजा स्वतो भयात् वृषभते वयम् रक्षिता मुहुः वर्षमारुता वैद्युतानला
न खलु गोपिकानन्दनो भवान् अखिल देहिनाम् अन्तरात्मदृक् घनसार्थितो विश्वगुप्तये उदेयिवान् सात्वतां कुले रचिता भयं वृष्णिदुर्यते शरणमीयुषां संसृतेर्भयात् परसरोरुहं कान्तकामदम् शिरसि धेहिनः श्रीकरग्रहम् जनार्तिहन् वीरयोषिताम् जनार्तिहन् वीरयोषिताम् जनस्मय ध्वंसनस्मित सखे भव किङ्करी स्मनो जलरुहाननं चारुदर्शय देहिनां पापकर्षणम्
श्रीनिकेतनम् मणिफणार्पितं ते पदाम्बुजम् विनुकुचेषु नः कृन्धि हृच्छयम् मधुरया गिरा वल्गुवाक्यया मनोज्ञया पुष्करे क्षण विकरेरिमा वीरमुह्यति अधरसीदुना आप्याययस्वनः तव कथामृतं तप्तजीवनम् कविभिरीडितं कृष्णा कल्मषापहम् श्रवणमङ्गलं कृष्णा श्रीमदाततम् विगृह्णन्ति ते कृष्णा भूरिदा जनाः तव कथामृतं कृष्णा तप्तजीवनम् प्रहसितं प्रिय कृष्णा प्रेम वीक्षणम्
कृष्णा ध्यानमङ्गलम् रहसि संविदो कृष्णा या हृदि स्पृशः नो मनः कृष्णा क्षोभयन्ति यद्व्रजात् कृष्णा चारयन् पशून् सुन्दरं कृष्णानाथाते पदम् शीलतृणाकुरैः कृष्णा सीदतीति नः मनः कृष्णा कान्त गच्छति परीक्षये कृष्णा नीलकुन्तलैः अनरुहाननं कृष्णा विप्रदावृतम् घनरजस्वलं कृष्णा दर्शयन् मुहुः मनसि न स्मरं कृष्णा वीरयच्छसि प्रणतकामदं कृष्णा पद्म
पद्मजार्चितम् कृष्णा पद्मजार्चितम् प्रणतकामदं कृष्णा पद्मजार्चितम् धरणिमण्डनं कृष्णा ध्येयमापदे धरणिमण्डलं कृष्णा ध्येयमापदे धरणिमण्डलं कृष्णा ध्येयमापदे चरणपङ्कजं कृष्णा शन्तमञ्चते चरणपङ्कजं कृष्णा शन्तमञ्चते चरणपङ्कजं कृष्णा शन्तमञ्चते रमणनस्तनेषु कृष्णार्पयादिहन् रमणनस्तनेषु कृष्णा अर्पयादिहन् रमणनस्तनेषु कृष्णा अर्पयादिहन् प्रणतकामदं कृष्णा पद्मजार्चितम् धरणिमण्डलं कृष्णा ध्येयमापदे चरणपङ्कजं कृष्णा शन्तमञ्चते रमणनस्तनेषु कृष्णा अर्पयादिहम् सुरतवर्धनं शोकनाशनम् सुरतवर्धनं शोकनाशनं सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् स्वरितवेणुना सुष्ठुचुम्बितं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणाम् इतररागविस्मारणं नृणाम् इतररागविस्मारणं नृणाम् इतरवीरनः ते अधरामृतम् इतरवीरनः ते अधरामृतम् इतरवीरनः ते अधरामृतम् स्वरवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागविस्मारणं नृणाम् इतरवीरनः ते अधरामृतम् अटति यद्भवान् अन्निकाननम् अटति यद्भवान् अन्निकाननम् अटति यद्भवान् अन्निकाननम् ऋतुयुगायते त्वामपश्यता त्रियुगायते त्वामपश्यताम् त्रियुगायते त्वामपश्यताम् सुन्दरम् कुटिलकुन्तलं श्रीमुखं च ते कुटिलकुन्तलं श्रीमुखं च ते कुटिलकुन्तलं श्रीमुखं च ते तदौदीक्षता पक्ष्मकृदृशा जडौदीक्षतां पक्ष्मकृदृशां जडौदीक्षतां पक्ष्मकृदृशाम् अटति यद्भवान् अन्निकाननम् त्रियुगायते त्वामपश्यताम् कुटिलकुन्तलं श्रीमुखं च ते जडौदीक्षतां पक्ष्मकृदृशाम् सुतान्वय भ्रातृबान्धवान् सुतान्वय भ्रातृबान्धवान् सुतान्वय भ्रातृबान्धवान् विलङ्घ्यते अन्त्यच्युतागताः विलङ्घ्यते अन्त्यच्युतागताः
गतिविदस्तव उद्गीतमोहिताः कवयोषितः कस्त्यजेन्निशे रहसि संविदं हृच्छयोदयम् रहसि संविदं हृच्छयोदयम् रहसिताननं प्रेम वीक्षणम् मधुरश्रियो वीक्ष्य दामते विदुरपि स्पृहा मुह्यते मनः रजवनौकसां व्यक्तिरङ्गते विमहन्त्यलं विश्वमङ्गलम् यमनाक्षनः त्वत्स्पृहात्मनाम् स्वजनहृद्रुजाम्यन्निषूदनम् ये सुजातचरणाम्बुरुहंस्तनेषु गीताशनैः प्रियदधि महि कर्कशेषु तेनाटवीम् अटसि तद्यदते न किंस्वित् पूर्वादिभिः भ्रमतिधिः भवनायुषां नः
गीतादर्शने प्रियतजीमहि कर्कशेषु तेनाटमीमटसि तद्यजते पूर्वादिभिः भवतिभिः भवतामिषामः। इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमांस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीगीतं नाम पूर्वार्धे रासक्रीडायां गोपीगीतं नाम पूर्वार्धे रासक्रीडायां गोपीगीतं नाम एकत्रिंशोऽध्यायः। एकत्रिंशोऽध्यायः। श्रीमद्भागवते महापुराणे